भीष्टां त्वमाश्रितानं न विपन्नराणा त्वमाश्रिता ह्याश्रितं प्रियन्ति। ओम रोगान सजानन पंचदुष्टा रुष्टा दुकामन सकलान भीष्टां त्वमाश्रितानं न विपन्नराणा त्वमाश्रिता ह्याश्रितं प्रियन्ति। ओम ऋषिरुवाच। ओम रोगान सजानन पंचदुष्टा रुष्टा दुकामन सकलान भीष्टां त्वमाश्रितानं न विपन्नराणा त्वमाश्रिता ह्याश्रितं प्रियन्ति। ओमित्युक्ता सुधावतं श्रोधुमर्लोचन ओंकारिणी भस्म सचरामिकाङ्गधा। ओम रोगान सजानन पंचदुष्टा रुष्टा दुकामन सकलान भीष्टां त्वमाश्रितानं न विपन्नराणा त्वमाश्रिता ह्याश्रितं प्रियन्ति। प्रहारेण शिरांसि कृतवान् वृतान्। ओम रोगान सजानन पंचदुष्टा रुष्टा दुकामन सकलान भीष्टां त्वमाश्रितानं न विपन्नराणा त्वमाश्रिता ह्याश्रितं प्रियन्ति। ओम विचिर्ण राणा त्वमाश्रिता ह्याश्रितं प्रियन्ति। ओम तस्यां हतां दृष्टायां सिंहे च विनिपातिते शीघ्रंगागमितं वदद्वा गृहीत्वा तङ्गताम्बिका। ओम रोगान शेषानन पञ्चितुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणा त्वामाश्रितायाश्रयतं प्रयन्ति। स्वाहा। इदमुग्रतारादिव्यै। ऋषिरुवाच।